अथ षोडशी कवचम्। देव्युवाच देवदेव महादेव भक्तानां प्रीतिदायका। सुचिन्तयन् महादेव्याः कवचं कथयस्व मे। श्रीमहादेव उवाच शृणु देवि प्रवक्ष्यामि कवचं देवदुर्लभम्। अप्रकाश्यं परङ्कुशं साधकाभीष्टसिद्धिदम्। अप्रकाश्यं परं गुह्यं साधकाभीष्टसिद्धिदम्। कवचस्य ऋषिर्देवी दक्षिणामूर्तिरव्ययः। छन्दःपङ्क्तिः समुद्दिष्टं देवी त्रिपुरसुन्दरी। धर्मार्थकाममोक्षाणां विनियोगस्तु साधने। वाग्भवं कामबीजं च शक्तिबीजं सुरेश्वरी। वाग्भवं पातु शीर्ष्णे मां कामबीजं तथा हृति। शक्तिबीजं सदा पातु नाभौ गुह्ये च पादयोः। ऐं क्लीं सौं वदने पातु बाला मां सर्वसिद्धये। सौः सकलह्रीं पातु भैरवी कण्ठदेशतः। सुन्दरी नाभिदेशे च शीर्षे कामकला सदा। भ्रूणासयोरन्तराले महात्रिपुरसुन्दरी। ललाटे सुभगा पातु भगा मां कण्ठदेशतः। भगो दयातु हृदये उदरे भगसर्पिणी। भगमाला नाभिदेशे लिङ्गे पातु मनोभवा। गुह्ये पातु महादेवी राजराजेश्वरी शिवा। चैतन्यरूपिणी पातु पादयोर्जगदम्बिका। नारायणी सर्वगात्रे सर्वकाये शुभङ्करी। ब्रह्माणी पातु मां पूर्वे दक्षिणे वैष्णवी तथा। पश्चिमे पातु वाराही उत्तरे च महेश्वरी। आग्नेय्यां पातु कौमारी महालक्ष्मीस्तु नैऋते। वायव्यां पातु चामुण्डा इन्द्राणी पातु ईशके। जले पातु महामाया पृथिव्यां सर्वमङ्गला। आकाशे पातु वरदा सर्वत्रिभुवनेश्वरी। इदं तु कवचं देव्या देवानामपि दुर्लभम्। यः पठेत् प्रातरुत्थाये शुचिप्रयतमानसः। नाधयो व्याधयस्तस्य न भयं च क्वचिद् भवेत्। न तु मारी भयं तस्य पातकानां भयं तथा। न दारिद्र्यवशं गच्छेत् तिष्ठेन्मृत्युवशेन च। गच्छेत् स्थिरं पुत्रं देवी गच्छेत् स्थिरपुरं देवी। सत्यं सत्यं वदाम्यहम् इदं कवचमज्ञात्वा श्रीविद्यां यो जपेत् प्रिये। स नाप्नोति फलं तस्य प्राप्नुयाच्छस्त्रघातनम्। इति सिद्धयामले श्रीषोडशी विद्या कवचं समाप्तम्।